चतुर्थस्कन्धः अथ द्वादशोऽध्यायः 12 chapters from श्लोका 28. मैत्रेय उवाच शम्य वैकुण्ठनियोज्य मुख्ययोः मधुच्युतं वाचकमुक्रमप्रियः मधुच्युतं वाचम् उरुक्रमप्रियः कृताभिषेककृतनित्यमङ्गलो मुनीं प्रणम्याशिम् अभ्यवादयत् मुनीन् प्रणम्याशिषम् अभ्यवादयत् परीत्याभ्यच्य दिष्ण्याग्र्यम् पार्षदौ अभिवन्द्य च एष तद् अधिष्ठातुम् बिभ्रद्रूपं हिरण्मयम् तदोत्तानपदः पुत्रः नदर्शान्तकमागतम् मृत्योर्मूर्ध्निपदं दत्त्वा आरुरोहाद्भुतं गृहम् तदा दुन्दुभयो नेदुः मृदङ्गपनवादयः गन्धर्वमुख्या प्रजगुः सेतुः कुसुमवृष्टयः रजस्वर्लोकमारुक्ष्यन् पुनीतिं जननीं ध्रुवः अन्वस्वरदगं हित्वा ीनां यास्ये त्रिविष्टपम् व्यवसितं तस्य
अवसाय सुरोत्तमो व्यवसाय सुरोत्तमो दर्शयामास देवीम् पुरो यानेन गच्छति तत्र तत्र प्रशंसद्भिः पथि वैमानिकैः अवकीर्यमानोदृशे ऋतुमयि क्रमशो ग्रहः त्रिलोकीं देवयानेन स्तोतिव्रज्य मुनीनपि परस्ताद्यद्ध्रुवगतिः विष्णोः पदमथाभ्यगात् यद्राजमानं स्वरुचैव सर्वतो लोकात्रयो ह्यनुनिभ्राजन्त एते यन्नाव्रजन् जन्तुषु येनुनग्रहा व्रजन्ति भद्राणि चरन्ति ये निशम् शान्ता समदृशः शुद्धाः सर्वभूतानुरञ्जनाः यान्त्यञ्जसाच्युतपदम् अच्युत प्रिय बान्धवाः इत्युत्थानपदपुत्रः ध्रुवकृष्णपरायणः अभूत्रयाणां लोकानां चूडामणिरिवामलः गम्भीरवेगो निमिषम् ज्योतिषां चक्रमाहितम् यस्मिन्
भ्रमति कौरव्य मेघ्यामिव गवां गणः महिमानं विलोक्यास्य नारदो भगवान् ऋषिः आतोऽध्यं विदुतं श्लोकान् तत्रे गायत्र चेतसाम् नारद उवाच नूनं सुनीते पतिदेवतायाः पतिदेवतायाः तपःप्रभावस्य सुतस्य तां गतिम् दृष्ट्वाभ्युपायान्ति वेदवादिनः नैवाधिगन्तुं प्रभवन्ति किं नृपाः यः पञ्चवर्षो गुरुदारवाक्षरैः भिन्नेन यातो हृदयेन दूयता वनं मदादेशकरोजितं प्रभुम् विगाय तद्भक्तगुणैः पराजितम् यक्षत्रबन्धुर्भुवि तस्याधिरूढम् अन्वारुरुक्षेदपि वर्षपूगैः तत्पञ्चवर्षो यदहोभिरल्पैः प्रसाद्य वैकुण्ठमवाप तत्पदम् मैत्रेय उवाच एतत्ते विहितं सर्वम् यत्पृष्टोऽहमिह त्वया ध्रुवस्य उद्धाम यशसः सरितं सम्मतं सताम् मैत्रेय उवाच एतत् सर्वं
आयुष्यम् पुण्यं स्वत्ययनं महत् वर्ग्यं द्रव्यं सौमनस्यम् प्रशस्त्यम् अघवर्षणम् तत्त्वैतत् श्रद्धया वीक्ष्णम् अच्युतः प्रियचेष्टितम् भवेद्भक्तिर्भगवती भवेद्भक्तिर्भगवती ययास्य क्लेशसंशयः महत्त्वम् इच्छतां तीर्थम् श्लोकशीलादयो गुणाः यत्र तेजस्तदिच्छूनाम् मानो यत्र मनस्विनाम् प्रयतः कीर्तये प्रातः समवाये द्विजन्मना सायं च पुण्यश्लोकस्य ध्रुवस्य चरितं महत् पौर्णमास्यांसि दीवाल्याम् द्वादश्यां श्रवणेऽथवा विनक्षये व्यतीपाते संक्रमेऽर्कदिनेऽपि वा श्रावये श्रद्धदानानां तीर्थपादपदाश्रयः न इच्छन् तत्रात्मनात्मानम् सन्तुष्ट इति सिद्ध्यति ज्ञानमज्ञाततत्त्वाय यो दद्यातत्पथे मृतम् कृपालोर्दीननाथस्य देवास्तु
देवास्यानुगृह्णते इदं मया ते विहितं कुरुद्वः ध्रुवस्य विख्यातविशुद्धकर्मणः उत्वार्धकक्रीडनकानि मातुः गृहं च विष्णुं शरणं यो जगाम